नत्वा सरस्वतीं देवीं सुतां पुण्यां करोम्यहं पाणिनीयप्रवेशाय नखसिद्धान्तकौमुदीम्। श्रीगणेशाय नमः। श्रीगुरुभ्यो नमः। अथ विसर्गसन्धिः। विसर्जनीयस्य सः खरी विष्णुस्त्राता वा सरी। सरी विसर्ग से विसर्ग वा हरिः सेते हरिस्सेते स सजुषो रुः पदान्तस्य सस्य सजुषस्य रुः स्यात्। अतो रोरप्लुताद प्लुते अप्लुतादतः परस्य रोरुः स्याद् प्लुतेति। शिवोर्चः हसि च तथा शिववन्द्यः। भो भगो अघो अपूर्वस्य योषि एतत्पूर्वस्य रोर्यादेशोचि। देवा इह देवा इह भोस् भगोस् अघोस् इति शान्तानि पाताः तेषां रोर्यत्वे कृते हलि सर्वेषां। भो भगो अघो अपूर्वस्य यस्य लोपः स्याद्धलि स्याद्धलि। भो देवाः भगो नमस्ते अघो याहि। रोः सुपि अहनो रेफादेशो न तु सुपि अहरहः अहर्गणः। रोरि रेफस्य रेफे परे लोपः ढ्रालोपे पूर्वस्य दीर्घोणः। ढरेफयोर्लोपनिमित्तयोः पूर्वस्याणो दीर्घः पुनारमते। हरिरम्यः शम्भुराजते अणः किं त्रिडः मृडः। मनस्रथ इत्यत्र ऋत्वे कृते हसि चेत्युत्वे रोरिति लोपे च प्राप्ते विप्रतिषेधे परं कार्यं तुल्यबलविरोधे परं कार्यं स्यात् इति लोपे प्राप्ते। पूर्वत्र सिद्धमिति रोरित्यस्य सिद्धत्वात् द्वित्वमेव मनोरथः। एतत्तदोः श्लोको कोर्णय समासे हलि अककारयोरेतत्तदोर्यः सुस्तस्य लोपो हलि न तु नय समासे। एष विष्णुः स शम्भुः अकुः किम् एषको रुद्रः अनय समासे किम् अस शिवः हलि किम् एषोत्र शोचि लोपे चेत्पादपूरणं स इत्यस्य सोर्लोपः स्यादचि पादश्चेल्लोपे सत्येव पूर्येत। सेमामभिड्ढि प्रभृतिं सैष दाशरथि रामः इति पंचसन्धिः इति विसर्गसन्धिः। ततः पंच इति विसर्गसन्धिः इति पंचसन्धिः।